राम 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 सुप्रभातं सर्वेषाम्। अद्य वयं रामोदन्ते सुन्दरकाण्डः इत्यस्य पाठस्य इति पाठं पश्यामः। तत्र आदौ मङ्गलं कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। हार्दं स्वागतं सर्वेषाम्। आदौ तत्र धातुरूपाणि पश्यामः। हेमा भगिनी। राम राम राम। दृश धातोः लट् लकार परस्मैपदरूपाणि। दृश धातोः लट् लकार परस्मैपदरूपाणि। दृश धातोः लट् लकार परस्मैपदरूपाणि। पश्यति पश्यतः पश्यन्ति, पश्यति पश्यतः पश्यन्ति, पश्यति पश्यतः पश्यन्ति। पश्यसि पश्यथः पश्यथ, पश्यसि पश्यथः पश्यथ, पश्यसि पश्यथः पश्यथ। पश्यामि पश्यावः पश्यामः, पश्यामि पश्यावः पश्यामः, पश्यामि पश्यावः पश्यामः। धन्यवादः भगिनी। धन्यवादः। प्रेमा भगिनी। नमस्ते। नमस्ते। दृश धातोः लृट् लकार परस्मैपदरूपाणि। दृश धातोः लृट् लकार परस्मैपदरूपाणि। Your voice is not clear, भगिनी। द्रक्ष्यति द्रक्ष्यतः द्रक्ष्यन्ति। इदानीं श्रूयते वा? आं श्रूयते। द्रक्ष्यति द्रक्ष्यतः द्रक्ष्यन्ति, द्रक्ष्यति द्रक्ष्यतः द्रक्ष्यन्ति। द्रक्ष्यसि द्रक्ष्यथः द्रक्ष्यथ, द्रक्ष्यसि द्रक्ष्यतः द्रक्ष्यथ, द्रक्ष्यसि द्रक्ष्यतः द्रक्ष्यथ। द्विवचनमपि महाप्राणं। द्रक्ष्यथः द्रक्ष्यथ, द्रक्ष्यथः द्रक्ष्यथ, द्रक्ष्यथः द्रक्ष्यथ। द्रक्ष्यामि द्रक्ष्यावः द्रक्ष्यामः, द्रक्ष्यामि द्रक्ष्यावः द्रक्ष्यामः, द्रक्ष्यामि द्रक्ष्यावः द्रक्ष्यामः। धन्यवादः भगिनी। धन्यवादः। नलिनी भगिनी। नमस्ते भगिनी। नमस्ते। दृश धातोः लोट् लकार परस्मैपदरूपाणि। दृश् धातोः लोट् लकार परस्मैपदरूपाणि। दृश् धातोः लोट् लकार परस्मैपदरूपाणि। पश्यतु पश्यतात् पश्यतां पश्यन्तु, पश्यतु पश्यतात् पश्यतां पश्यन्तु, पश्यतु पश्यतात् पश्यतां पश्यन्तु। पश्य पश्यतात् पश्यतं पश्यत, पश्य पश्यतात् पश्यतं पश्यत, पश्यत पश्यतात् पश्यतं पश्यत। पश्यानि पश्याव पश्याम, पश्याणि पश्याव पश्याम, पश्याणि पश्याव पश्यामः। धन्यवादः। धन्यवादः। रञ्जिनी भगिनी। नमस्ते भगिनी। नमस्ते। दृश धातोः लङ् लकार परस्मैपदरूपाणि। दृश् धातोः लङ् लकार परस्मैपदरूपाणि। अपश्यत् अपश्यत् अपश्यताम् अपश्यन्, अपश्यत् अपश्यताम् अपश्यन्, अपश्यत् अपश्यताम् अपश्यन्। अपश्यः अपश्यतम् अपश्यत, अपश्यः अपश्यतम् अपश्यत, अपश्यः अपश्यतम् अपश्यत। अपश्यम् अपश्याव अपश्याम, अपश्यम् अपश्याव अपश्याम, अपश्यम् अपश्याव अपश्याम। धन्यवादः भगिनी। धन्यवादः। प्रकाश मोहिनी भगिनी। नमस्ते।
दृश् धातोः विधिलिङ् लकार परस्मैपदरूपाणि दृश् धातोः विधिलिङ् लकार परस्मैपद रूपाणि दृश् धातोः विधिलिङ् लकार परस्मैपद रूपाणि पश्येत् पश्येतां पश्येयुः पश्येत् पश्येतां पश्येयुः पश्येत् पश्येतां पश्येयुः पश्येः पश्येतं पश्येत पश्येः पश्येतं पश्येत पश्येः पश्येतं पश्येत पश्येयं पश्येव पश्येम पश्येयं पश्येव पश्येम पश्येयं पश्येव पश्येम धन्यवादः भगिनी ललिता भगिनी नमस्ते नमस्ते दृश् धातोः लिट् लकार परस्मैपदरूपाणि दृश् धातोः लिट् लकार परस्मैपदरूपाणि ददर्श ददृशतुः ददृशुः ददर्श ददर्शदुः ददर्शुः ददर्श ददर्शदुः ददर्शुः तत्र ददृशतुः ददृशुः ददर्श ददर्शदुः ददर्शुः ददर्श ददर्शदुः ददर्शुः ददृशतुः ददर्शदुः ददृ दृश्यते we say no ददृशदुः ददृशुः ओके ददर्शिथ दद्रष्ट ददर्शितः दद्रष्टा ददृशतुः ददृश ददृशतुः ददृशः ददृशा ददर्शितः ददर्श ददर्शदुः ददर्शा ददर्श ददृशिव ददृशिम ददर्श ददर्शिव ददर्शिम ददर्श ददर्शिव ददर्शिम करेक्ट धन्यवादः भगिनी धन्यवादः तत्र बहुत्र वयं श्लोकेषु पश्यामः ददर्श इति तस्य रूपाणि एवं भवति पुनः एतं लकारं पुनः एकवारम् अभ्यासं कुर्मः अमिता भगिनी राम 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 कैन हियर मी राम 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 ओके दृश् धातोः लिट् लकार परस्मैपदरूपाणि दृश् धातोः लिट् लकार परस्मैपदरूपाणि दृश् ददर्श धातोः वदतु लिट् लकार परस्मैपदरूपाणि ददर्श ददृशतुः ददृशुः ददर्श ददृशतुः ददृशुः ददर्श ददृशतुः ददृशुः ददर्शिथ दद्रष्ट ददृशथुः ददृश ददृशथ दद्रष्ट ददृशथुः ददृश ददृशथ ददृष्ट ददृशथुः ददृश so here in madhyama purusha first one dadarshitha so tatra dakarah eva ubhayatra but in dvivachana dadrishathuhu the second one will be the plus ru dadrishathuhu dadrisha okay dadarsha dadrishiva dadrishima ददर्श ददृशिव ददृशिमा ददर्श ददृशिव ददृशिमा धन्यवादः भगिनी धन्यवादः एवं तत्र दृश् धातोः पञ्चलकारेषु रूपाणि वयं ज्ञातवन्तः अग्रे पाठं प्रति पश्यामः 12 पाठः रामोदन्ते सुन्दरकाण्डः इति सो रामोदन्तः रामस्य उदन्तः रामोदन्तः a story of Ramayana or Rama story of Rama is known as Ramodanta
रामोदन्तस्य कर्ता कः इत्यत्र अयमेव कर्ता इति सम्यक् न ज्ञायते, अतः द विद्वांसा says this is an unknown poetry or unknown काव्य, अज्ञातकर्तृकं काव्यम् इति वदन्ति। परन्तु केचन परमेश्वरः इति कश्चन कविः रामोदन्तं लिखितवान् इत्यपि वदन्ति। अतः तत्र अयमेव कर्ता इत्यत्र प्रमाणं तथा नोपलभ्यते, अतः अज्ञातकर्तृकम् इदं काव्यम् इति उच्यते। तर्हि अत्र किं रामोदन्ते के विषयाः अत्र निरूपिताः इति चेत् वाल्मीकिरामायणस्य सारः यथा सप्तकाण्डेषु तत्र विभागः वर्तते, तद्वत् अत्रापि रामोदन्तः अपि काण्डाधारेण काण्डेषु याः कथाः अथवा ये अंशाः उक्ताः तेषां सारम् अत्र सङ्गृह्णाति। रामोदन्ते तेषां सङ्ग्रहणम् अस्ति। तथैव यथा तत्र काण्डाधारेण विभागाः दृश्यन्ते, तदत्र श्लोकेषु तं विभागं वयं द्रष्टुं शक्नुमः। ततः अत्र रामोदन्ते तत्र केचन 200 श्लोकाः सन्ति इति वदन्ति, केचन 156 श्लोकाः सन्ति इत्यपि वदन्ति। तत्र श्लोकसङ्ख्यायां भेदः दृश्यते। एवमेव इदं काव्यं रामोदन्तः इति काव्यं तत्र केरलेषु प्रसिद्धमस्ति। तत्र अस्य उदन्तस्य पापुलारिटी which is in Kerala it is very popular. तत्र बालानां यः कोऽपि तत्र संस्कृतं पठितुम् इच्छति चेत् तत्र आदौ यथा वयं शब्दरूपाणि धातुरूपाणि एवं वाक्यरचना इत्यादि अभ्यासं कुर्मः, तद्वत् इदं काव्यं काव्यस्य अध्ययनार्थम् इदं काव्यम् आदिमम् अथवा an entry level इति वक्तुं शक्नुमः। सो अत्र तत्र रामोदन्ते अस्माकं तृतीयपाठ्यक्रमे सुन्दरकाण्डः तत्र स्थापितः वर्तते। तत्र केचन श्लोकाः ततः उद्धृताः, तत्र 15 श्लोकाः अस्माकं पाठ्यक्रमे सन्ति। तेषां विवरणम् अस्मिन् वर्गे वयं यथाशक्ति पश्यामः। राज्यलक्ष्मी भगिनी, राम राम राम, कैन यू हियर मी? हरि ओम्। श्लोकं पाठयामि, अनुवदतु। अभिवाद्याथ सकलान् अभिवाद्यात सकलान् अमरान् पवनात्मजः अमरान् पवनात्मजः पुप्लुवे च गिरेस्तस्मात् विलङ्घयितुमर्णवम् विलङ्घयितुमर्णवम्। धन्यवादाः भगिनी। धन्यवादः। सो रविशंकर महोदय, कैन यू डू द पद विभाग? अभिवाद्याथ सकलान् अमरान् पवन आत्मजः पुप्लुवे च गिरः तस्मात् विलङ्घयितुम् अर्णवम्। Okay, just remember the tumun form. Langhayitum, vilangayitum, अर्णवम्। just split the word gires tasmat mahodaya. गिरः रेफादेशा निसर्गसर्जितमेव तस्मात् गिरः, then sakaradesha, then tasmat. So how will you split that? Giraha tasmat or how?
गिरः गिरः तस्मात् या फर्स्ट रेफा गिरेः सकार so ekara is there, no? गिरेः तस्मात्. गिरेः तस्मात्. Yes, धन्यवादः महोदय. Thank you. तर्हि तत्र पदविभागं पश्यामः. अभिवाद्य अथ इति विभागः. अभिवाद्य अथ सकलान् अमरान् पवन आत्मजः. पवनात्मजः इति सवर्णदीर्घसन्धिः अस्ति. पवनात्मजः पुप्लुवे च गिरेः तस्मात्, गिरेस्तस्मात् सकारादेशः विसर्गसन्धिः. विलङ्घयितुम् अर्णवम् इति तत्र पदविभागः. अन्वयं पश्यामः. अथ सकलान् अमरान् अभिवाद्य अर्णवं विलङ्घयितुं तस्मात् गिरेः पुप्लुवे च. अत्र इतः पूर्वं किं भवति? तत्र इदानीं सुन्दरकाण्डः अस्ति. सुन्दरकाण्डस्य पूर्वं किं भवति? तत्र पूर्वदृष्टान्तं किञ्चित् ज्ञास्यामः. अत्र तत्र यदा रामसुग्रीवयोः सख्यं भवति, ततः वालिनः वधं कृत्वा अनन्तरं सुग्रीवः किं करोति? यथा पूर्वं दत्तं भवति वचनम्, अहमपि भवतः पत्न्याः अन्वेषणे साहाय्यं करिष्यामि इति तेन उक्तमासीत्. तदनुगुणं सः इदानीं किं करोति? सर्वान् वानरान् अपि तत्र सीताम् अन्वेष्टुं सर्वासु दिक्षु वानरान् प्रेषयति. अतः सुग्रीवः सीताम् अन्वेष्टुं वानरान् सर्वासु दिक्षु प्रेषयति. अत्र ततः परं देन्, अतः अथ इति तत्र देन् इति वक्तुं कस्मात् अनन्तरम् इति प्रश्नः चेत् एतस्मात्. एवं सः वानरान् सीताम् अन्वेष्टुं यदा चतुर्षु दिक्षु अथवा सर्वासु दिक्षु प्रेषयति, ततः परं किं भवति? अभिवाद्याथ सकलान् अमरान् पवनात्मजः पुप्लुवे च गिरेस्तस्मात् पारं प्राप महोदधेः. So in this shloka there are some what we call pathantara variations will be there in the Ramodanta. For example, here in this shloka, if you see Pupluvecha Gires Tasmat, we have this version in Tritiya textbook, but somewhere it is Pupluvecha Mahendra Adrehe. So pathantara is there. So let us see the example Anvayartha here. Atha. So Atha means after when Sugriva sends all the Vanaras to search Sita, after that ityatra Atha. Then Sakalan Amaran Sarvan Devatan Sarvaha Devataha. Amaraha ityukte Devaha अथवा देवता इति अर्थः. सर्वान् देवान् किं करोति? अभिवाद्य प्रणम्य नमस्कृत्य पवनात्मजः. कः? पवनस्य आत्मजः, पवनात्मजः हनुमान् मारुतिः. अत्र पवनः नाम वायुः इत्यर्थः. वायुसुतः कः? आञ्जनेयः इति. सः प्रणम्य किं करोति? अर्णवं नाम समुद्रं, सागरं. अर्णवं विलङ्घयितुं नाम लङ्घनं कर्तुम् अथवा टु क्रॉस्. कस्मात्? अस्मात् तीरात् अन्यं तीरम्, अपरं तीरं प्राप्तुं. अतः विलङ्घयितुं, पारं प्राप्तुं. तस्मात् गिरेः. तस्मात् नाम महेन्द्र पर्वते आसन्ते दक्षिणस्यां दिशि हनुमान्, जाम्बवान् इत्यादयः तत्र प्रेषिताः सुग्रीवेण. सो तत्र महेन्द्र नामकः कश्चन पर्वतः आसीत्. तस्मात् गिरेः, तस्मात् महेन्द्र गिरेः, महेन्द्र पर्वतात् पुप्लुवे उत्प्लवनं कृतवान्, उत्प्लुतवान् अथवा लङ्घनं कृतवान्.
पुप्लुवे नाम ही जम्प्ड इति अर्थः। एवं तस्मात् सः लङ्घनं कृतवान्। एवं तत्र किं करोति, यदा लङ्घनं करोति ततः किं भवति इति एवम् अग्रे कथायाम् उच्यते। आदौ तस्य किं भावार्थं पश्यामः। किं भवति, यदा यदा सुग्रीवेण हनुमतः सेना तत्र दक्षिणस्यां दिशि प्रेषितः, तदानीं सः तत्र महेन्द्रपर्वते ते सर्वे स्थिताः आसन्। ततः जाम्बवान् अपि वदति भवतः सामर्थ्यम् एवमस्ति इत्यादिकं सर्वं वदति। ततः सः किं करोति, सर्वान् अपि देवान् सः प्रणिपत्य प्रणामं कृत्वा नमस्कृत्य किं करोति, समुद्रस्य अपरं पारं टु क्रॉस् द ओशन अपरं पारं प्राप्तुं सः महेन्द्रपर्वतं किं करोति, महेन्द्रपर्वतात् सः उत्प्लवनं करोति, सः कूर्दनं करोति, अर्थात् ततः लङ्घनं करोति, लङ्घनं कृतवान् इति अर्थः। एवं तत्र अथ सर्वान् देवान् नमस्कृत्य पवनात्मजः आञ्जनेयः समुद्रस्य अपरतीरं प्राप्तुं तस्मात् महेन्द्रपर्वतात्, तस्मात् अद्रेः महेन्द्रपर्वतात् उत्प्लुतवान्। He jumped from the mountain to cross the sea इति तत्र प्रथम श्लोकस्य अर्थः एवम् अस्ति। अस्य व्याकरणविशेषान् वदामः। पद्मावती भगिनी। अभिवाद्य ल्यप्रत्ययः अभि उपसर्गपूर्वकस्य वदवाद धातोः ल्यप्रत्ययः अथ च अव्ययम् सकलान् अमरान् अकारान्तः पुंलिङ्गः सकल शब्दः द्वितीय विभक्ति बहुवचनरूपम् अकारान्तः पुंलिङ्गः अमर शब्दः द्वितीय विभक्ति बहुवचनं पवनात्मजः अकारान्तः पुंलिङ्ग पवनात्मज शब्दः प्रथमा विभक्ति एकवचनं पवनस्य आत्मजः षष्ठी विभक्ति रूपं भवति। सम्यक् वा? पुप्लुवे प्लव शब्दस्य लिट् लकारं न जानामि अहम्। अस्तु, लिट् लकारः सम्यक् भगिनि। लिट्लकारः प्रथमपुरुषः एकवचनरूपं पुप्लुवे। एवं गिरेः इकारान्तः पुंलिङ्गः गिरिशब्दः पञ्चमी विभक्तिः एकवचनरूपं गिरेः। धन्यवादः भगिनि। धन्यवादः। सो अत्र अमरान् इत्यस्य किं भवति, विशेषणरूपेण सकलान् इति शब्दः वर्तते। अतः उभयोः अपि समानविभक्तिवचनं भवति, समानलिङ्गविभक्तिवचनं भवति। अमरान्, अमरः देवः इति। सो गिरेः, गिरिः इति शब्दः, यथा तत्र हरिशब्दं वयं जानीमः तद्वत् गिरिशब्दस्यापि रूपाणि भवन्ति। तत्र हरेः, हरिभ्यां, हरिभ्यः इति पञ्चमी विभक्तिः। एवमेव गिरेः, गिरिभ्यां, गिरिभ्यः। तस्मात् इति तत्र अस्ति, अतः पञ्चमी विभक्तिः। तस्मात् गिरेः। नलिनी भगिनी, क्षम्यतां, पद्मावती। व्याकरण अंशाः तस्मात् पञ्चमी विभक्ति एकवचनं दकारान्त शब्दस्य पञ्चमी विभक्ति एकवचनं विलङ्घयितुं तुमुन् प्रत्यान्तं अर्णवं समुद्रं द्वितीय विभक्ति एकवचनं। सम्यक्, धन्यवादः भगिनि। सो दकारान्तः पुल्लिङ्गः, तच्छब्दः तत्र सप्तमी विभक्तौ तस्मात् इति पञ्चमी विभक्तौ एकवचनरूपं भवति, तस्मात् इति। विलङ्घयितुं, वि उपसर्गपूर्वक लङ्घ् धातोः तत्र यदा तुमुन् प्रत्ययः योजितं भवति तदानीं
विलङ्घयितुम् इति रूपं प्राप्नुमः। तथैव अर्णवम्, अर्णवः इति पुल्लिङ्गशब्दः, द्वितीया विभक्ति एकवचनम् अर्णवम् इति भवति। अनुराधा भगिनी। नमस्कारः। नमस्ते। हम्म। ससमुल्लङ्घ्य मैनाकम्, ससमुल्लङ्घ्य मैनाकम्, ससमुल्लङ्घ्य मैनाकम्, लकारद्वयमस्ति, सो ससमुल्लङ्घ्य मैनाकम्, ससमुल्लङ्घ्य मैनाकम्, सुरसामभिवाद्य च, सुरसामभिवाद्य च, सुरसामभिवाद्य च, निहत्य सिंहिकां नीत्या, निहत्य सिंहिकां नीत्या, निहत्य सिंहिकां नीत्या, पारं प्राप महोदधेः, पारं प्राप महोदधेः, पारं प्राप महोदधेः, दधेः, दधेः। पुनः एकवारं वदामि वा? अस्तु। ससमुल्लङ्घ्य मैनाकं लङ्घ्य, लङ्घ्य ससमुल्लङ्घ्य मैनाकं सुरसामभिवाद्य च, निहत्य सिंहिकां नीत्या, पारं प्राप महोदधेः। धन्यवादः भगिनी। धन्यवादः। गोपाल महोदय, प्लीज डू द पदविभाग। समुल्लङ्घ्य मैनाकं सुरसाम् अभिवाद्य च, निहत्य सिंहिकां नीत्या, पारं प्राप महोदधेः। सम्यक्, धन्यवादः महोदय। सः समुल्लङ्घ्य मैनाकं सुरसाम् अभिवाद्य च, निहत्य सिंहिकां नीत्या, पारं प्राप महोदधेः इति पदविभागः, पदच्छेदः। अन्वयः कः इति चेत् सः मैनाकम् उल्लङ्घ्य सुरसाम् अभिवाद्य नीत्या सिंहिकां निहत्य च महोदधेः पारं प्राप। अत्र वस्तुतः रामायणे त्रयः अपि सन्दर्भाः तत्र भिन्न भिन्न सर्गेषु उक्ताः, परन्तु अत्र सर्वेषां सन्दर्भाणां संकलनम् अथवा एकत्रीकृत्य अत्र निर्दिष्टमस्ति। सः इत्यत्र कः? आञ्जनेयः। पूर्वं कः उत्प्लुतवान् इति अस्माभिः ज्ञातम्। आञ्जनेय jumped from the mountain इति अस्माभिः ज्ञातम्। सो सः refers to आञ्जनेय, हनुमान्। मैनाकं, मैनाकपर्वतम्। After when he was crossing the sea, then Mainaka Parvata, that Parvata came from the sea. Tatra Mainakam Samullangya, Langhanam Kritva. After having overcome, Vilangya Surasam. Surasa is a Nagamata. She is also a Rakshasi. Also, Surasam Abhivadya, Abhivadya, Pranamya, Namaskritya, Namaskaram Kritva, Surasam Abhivadya, Nitya Simhikam Nihatya. Nitya ityatra Niti Margena. Tatra Kimartham Tatha Kim Niti Margena Jetavyam Tatha Apatitam iti che. Tatra, when he was crossing the sea, all three type of vignas Anjaneya faces, like Satvika Vigna, Rajasika Vigna and Tamasika Vigna. So for the Mainaka Parvata is an example for Satvika Vigna. Why Satvika Vigna we call means, he said that
you are Kesari, you are a Kesari Nandana, and he has helped me a lot. So you have to take a rest in my अतिथि सत्कारं स्वीकृत्य you can go इति सः मैनाकः किं वदति, एवं तं निरोधं करोति. तत्र यथा लङ्घनं कुर्वन् आसीत् तदानीम् अकस्मात् समुद्रमध्यात् उद्भूय आञ्जनेयं हनुमन्तं तत्र स्थगयति. तदानीं सः किं करोति, आञ्जनेयः वदति इदानीं तत्र विश्रान्ति स्वीकरणार्थं तत्र समयः नास्ति, अतः अहं किं रामस्य कार्यसाधने कृतनिश्चयः अस्मि, अतः अधुना अहं तत्र स्थातुं न शक्नोमि इति उक्त्वा सः ततः उत्प्लवनं करोति. अतः किमस्ति अत्र श्लोके, सः अतः मैनाकं किं करोति, मैनाकं समुल्लङ्घ्य, एवं तत्र सात्विकविघ्नः दर्शितः. आफ्टर् दट् राजसिकविघ्न, रजरूपविघ्नः का सुरसा रूपेण तत्र समागतः. किं करोति सा सुरसा, we all know the story. सुरसा तत्र हनुमन्तं तत्र तस्य किं वदति छायया हनुमन्तं किं करोति, स्थगयति. ततः सः इतस्ततः गन्तुं न शक्नोति, तथा सः स्थगयति. स्थगयित्वा तत्र रामायणे किम् उक्तमस्ति, अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम् इति सुरसा वदति. तथा कथं सः निराकर्तुं न शक्नोति. यदि निराकरोति पुनश्च सा सुरसा वदति, अहम् ईश्वरेणेव अत्र भवान् ईश्वरेणेव प्रेषितः अस्ति, अतः अद्य मम भोजनं भविष्यति भवान् इति सर्वं वदति. एवं यदि सः आञ्जनेयः ताम् अस्तु अहं न आगच्छामि इति यदि अवदिश्यत्, तर्हि सा इतोपि किञ्चित् कष्टं ददाति स्म अथवा दद्यात्. अतः सः नीतिमार्गेण किं करोति, तां वदति, पश्यतु अहं रामस्य कार्यार्थं गच्छन् अस्मि, सुग्रीवस्य किं दूतः अस्मि अहम्, अतः रामस्य कार्यार्थं गच्छन् अस्मि. यदि भवती तत्र रामस्य पत्न्याः अन्वेषणे साहाय्यं करिष्यति तर्हि उत्तमं भवति. ततः परम् अहं भवत्याः आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते इति तत्र रामायणे एवं तत्र वाक्यमस्ति. अतः सः युक्त्या इदानीं सुरसयापि किं भवेत्, तस्याः मनसि अपि किं भवेत्, अस्तु अयम् आगच्छेत् इति तस्याः अपि विश्वासः यथा उत्पद्येत तद्वत् he said politely, he says I will come back and I will enter your mouth इति सर्वं वदति. ततः अग्रे कथा तु अस्ति. एवम् अत्र नीतिमार्गेण सिंहिकां निहत्य, सिंहिकां मारयित्वा अथवा हत्वा हननं कृत्वा महोदधेः पारं प्राप. महोदधेः समुद्रस्य पारं तटं तीरं प्राप्तवान् इति अर्थः. सो तत्र तात्पर्यं पश्यामः. हनुमान् मैनाकं विलङ्घ्य सुरसां नागमातरं नमस्कृत्य नीतिमार्गेण सिंहिकां निहत्य. सिंहिका तत्र का लङ्कानगर्याः सा लङ्किनी भवति. सिंहिका इति अपरा राक्षसी, तामपि निहत्य मारयित्वा समुद्रस्य तटम् अपरं तीरं, समुद्रस्य सागरस्य अपरं तीरं सः प्राप्तवान् इति अस्य श्लोकस्य सारः. व्याकरणविशेषान् पश्यामः. नलिनी भगिनी. नमस्ते भगिनी. नमस्ते. सः
दकारान्तक पुल्लिङ्गः तत् शब्दः हम्म, प्रथमा विभक्ति एकवचनं सम्यक् समुल्लङ्घ्य तद् लप्यप्रत्ययं कथं भवति इति सम् सम उपसर्गपूर्वक सम and उत् उपसर्गपूर्वक उत् is there, okay. Yes. उत् लङ्घ्य अस्तु धातु okay. मैनाकं मैनाकम् is मैनाकम् is द्वितीया विभक्ति परन्तु मैनाकः इति शब्दं भगिनि मैनाक इति शब्दः यस् मैनाक अकारान्तः पुल्लिङ्गः मैनाक शब्दः प्रथम द्वितीया विभक्ति एकवचनं सम्यक् सुरसां सुरसा आकारान्तः स्त्रीलिङ्गः प्रथम द्वितीया विभक्ति एकवचनम् अभिवाद्य वाद्य अभिवाद्य also लभ्य प्रत्ययम् अभि इति उपसर्गपूर्वक what is that ma'am वद व्यक्तायां वाचि वद् धातु अस्तु निजन्तं च निजन्तात् ओके दिस् निजन्तमा ओके लभ्यम् अस्तु धन्यवादः चकार च I am unable to see the down portion. What is that? ओके च is अव्ययम् सम्यक् धन्यवादः भगिनी धन्यवादः सो एवं तत्र शब्दरूपाणि वयं ज्ञातवन्तः तदनुगुणं किं व्याकरणविशेषान् अपि वयं अस्माभिः ज्ञातव्यं भवति अमिता भगिनी निहत्य अनहिंसावृत्यो धातु ल्यप् ल्यप् प्रत्ययः इस् देयर उपसर्ग or not उपसर्ग नि उपसर्ग सम्यक् सिंहिकां आकारान्त स्त्रीलिङ्ग द्वितीय विभक्ति एकवचन सम्यक् नीत्या नीत्या नी धातु नीत्या इस् अ वाट् नामपद सुबन्त नामपद नीत्या politely नीत्या by politeness नीत्या so it will be like mati शब्द like mati नीति शब्दः ईकारान्त स्त्रीलिङ्गः नीति शब्दः तृतीय विभक्ति एकवचनं सम्यक् पारं पारं इस् पारशब्द अकारान्त नपुंसक पारं अकारान्त नपुंसक द्वितीय विभक्ति एकवचनं सम्यक् प्राप प्र उपसर्ग आप विभौ आप धातु and प्राप is लिट्लकार प्रथम पुरुष लिट्लकार प्रथम विभक्ति लिट्लकार प्रथम पुरुष एकवचनं प्राप्तुः प्रापुः महोदधेः महोदधी ईकारान्त पुल्लिङ्गः सप्तमी एकवचन सप्तमी वा सप्तमी महोदधेः षष्ठी विभक्ति प्रथम पुरुष एकवचनं सम्यक् धन्यवादः भगिनी तत्र महान् उदधिः नाम समुद्रः इत्यर्थः
तस्य महोदधेः इति भवति। इकारान्तः पुल्लिङ्गः उदधि किं यथा हरिशब्दः भवति तद्वत् महोदधि शब्दः षष्ठीविभक्ति एकवचनरूपं भवति। ततः किं भवति? इदानीं सः समुद्रस्य अपरं तीरं प्राप्तवान् अस्ति। आफ्टर् दट् वाट् हेपन्स्? राज्यलक्ष्मी भगिनी, हरि ओम्। लङ्काधिदेवतां जित्वा लङ्कादिदेवतां जित्वा लङ्कादिदेवतां जित्वा तां प्रविश्यानिलात्मजः तां प्रविश्यानिलात्मजः तां प्रविश्या क्षम्यतां तां प्रविश्यानिलात्मजः सीतां विचिन्वन्नद्राक्षीत् सीतां विचिन्वन् द्राक्षीत् सीतां विचिन्वन् निद्राक्षीत् विचिन्वन् अद्राक्षीत् विचिन्वन् अद्राक्षीत् सीतां विचिन्वन्नद्राक्षीत् सीतां विचिन्वद्राक्षीत् विचिन्वन्नद्राक्षीत् विचिन्वद्राक्षीत् प्राक्टिस् दट् भगिनि। आ निद्राणं निशिरावणं निद्राणां निशिरावणं निद्राणां निशिरावणं निद्राणं निशिरावणं निद्राणं निशिरावणं। धन्यवादः। धन्यवादः। सुधा भगिनी, प्लीज डू द पदविभाग। नमस्ते। नमस्ते। लंका देवतां जित्वा तां प्रविश्य अनिलात्मजः सीतां विचिन्वन् अद्राक्षीत् निद्राणं निशि रावणम्। सम्यक्, धन्यवादः भगिनी। धन्यवादः। सो लङ्का अधिदेवतां, तत्र सन्धिः वर्तते लङ्काधिदेवताम् इति। जित्वा तां प्रविश्य अनिल आत्मजः, अनिलः नाम वायुः इत्यर्थः। अनिलात्मजः सीतां विचिन्वन् अद्राक्षीत् निद्राणं निशि रावणम्। अन्वयः कः इति चेत् अनिलात्मजः लङ्काधिदेवतां जित्वा तां प्रविश्य सीतां विचिन्वन् निशि निद्राणं रावणम् अद्राक्षीत् इति तत्र अन्वयः भवति। इदानीं पूर्वस्मिन् श्लोके वयं किं ज्ञातवन्तः? सः पारं प्राप महोदधेः, किं समुद्रस्य तीरम् अपरं तीरं सः प्राप्तवान् इति तत्र अस्माभिः ज्ञातम्। ततः लङ्काप्रवेशः करणीयः। लङ्काप्रवेशे तत्र लङ्किणी इति काचित् लङ्कां या तत्र यथा अन्यैः न गन्तव्यं तथा सा तत्र रक्षणां, लङ्कायाः रक्षणं कुर्वती आसीत्। अतः तस्याः प्रवेशः बहु कठिनः आसीत् इति तत्र वाल्मीकिरामायणे एवम् उच्यते। कदा प्रविशति इति चेत् सूर्ये चास्तङ्गते रात्रौ देहं संक्षिप्य मारुतिः। सः अहम् एवम् अनेन वेषेण गच्छामि चेत् तत्र लङ्कां प्रवेष्टुम् अहं न शक्नोमि इति विचिन्त्य सः किं करोति? पृषदंशकमात्रः सन् बभूवाद्भुत दर्शनः। लघु पृषदंशक रूपं सम्प्राप्य तत्र प्रदोषकाले, यदा प्रदोषकालः समायातः तदानीं तां पुरीं, तां लङ्कां सः प्रविष्टवान् इति, निशायां सः प्रविष्टवान् इति तत्र वाल्मीकिरामायणे एवं तत्र कथा अस्ति। अत्र
लङ्काधिदेवतां जित्वा, तत्रापि लङ्काधिदेवतायाः तत्र सन्दर्भः तथा वर्तते, कः भवान् इति सर्वं बहुरूपेण पृच्छति। तदानीं सः वदति, नैव अहम् एतां नगरीं द्रष्टुम् आगतवान् अस्मि। अत्र बहुविधानि भवनानि, सुन्दराणि भवनानि सन्ति, पुनः उपवनानि सन्ति, तानि सर्वाणि अपि अहं द्रष्टुम् आगतः अस्मि। इदमेव मम मुख्यं कार्यम्। इदानीं सः कपिरूपेण दृश्यते खलु, अतः सः तथा वदति। सः किमर्थम् आगतवान् इति नैजं कारणं सः न वदति। अतः एवम् उक्त्वा तदानीं लङ्काधिदेवता सा अपि अस्तु, एषः स्वस्य भोजनार्थम् इत्यादि मर्कटबुद्धिः इति विचिन्त्य सा अपि तत्र तं तस्मै अनुमतिं प्रदाय लङ्कां प्रदास्यति। ततः सः लङ्काम् आगच्छति। ततः प्रविश्य अनिलात्मजः सीतां विचिन्वन् अद्राक्षीत्। एवं सीतायाः अन्वेषणकार्यं सः आरम्भं करोति। तत्र कथं गच्छति, एकैकम् अंशमपि लघु लघु स्थानानि अपि सः अन्वेषणं करोति। भवनात् भवनम् एवं कूर्दनं कृत्वा तत्र अस्ति वा इत्यादि सर्वं बहुत्र सः अन्वेषणं करोति। तत्र रामायणे कथम् उक्तम् अस्ति इत्युक्ते, चतुरङ्गुलमात्रोऽपि नावकाशः स विद्यते। चतुरङ्गुलमात्रमपि सः स्थलं, तादृश स्थलमपि सः तेन न दृष्टम् इति नास्ति, सर्वत्र अपि सः सीताम् अन्विषति इति तत्र वदति। ततः एवं यदा अन्वेषणं कुर्वन् आसीत्, तदानीं सः कस्मिंश्चित् अन्तःपुरे सः कं पश्यति, रावणं सः पश्यति। किं कुर्वन् आसीत् रावणः इति चेत् निद्रां कुर्वन् आसीत्। अतः निद्राणम् इति तत्र रावणस्य किम् अस्ति, विशेषणम् अत्र अस्ति। कीदृशं रावणं, निद्राणं रावणं सः अद्राक्षीत्, दृष्टवान् इति अर्थः। तर्हि अन्वयार्थं पश्यामः। अनिलात्मजः पवनपुत्रः, लङ्काधिदेवतां, लङ्कायाः अधिदेवता, लङ्काधिदेवता, तां, one who is protecting the Lanka, तां सः जित्वा, ततः पराजित्य, तां पराजित्य इति तत्र भवति। तस्याः लङ्कादिदेवतायाः अनुमतिं प्राप्य सः तां प्रविश्य, ताम् इत्यत्र लङ्का इति, तत्र लङ्काधिदेवता इत्यत्र लङ्का इति निर्देशः अस्ति। सो तां लङ्कानगरीं प्रविश्य, आफ्टर् एण्टरिङ्ग् लङ्का, सीतां विचिन्वन् इत्युक्ते अन्वेषणम् इति अर्थः। सीता नाम जानकी, रामस्य पत्नीं सीतां विचिन्वन्, अन्वेषणं कुर्वन् यदा आसीत्, तदा सः किं पश्यति, सः रावणं पश्यति। कदा पश्यति, निशि, रात्रौ सः सुप्तं रावणं, निद्रां कुर्वन्तं रावणं सः अद्राक्षीत् अपश्यत् इति अर्थः। निद्राणं रावणं सः अपश्यत् अथवा ददर्श, लिट्लकाररूपे ददर्श इति भवति। भावार्थं पश्यामः। पवनात्मजः लङ्कायाः अधिदेवतां विजित्य लङ्कां प्रविश्य जानकीम् अन्विष्यन् रात्रौ सुप्तं रावणं ददर्श। एवं यदा सः लङ्कादिदेवतां विजित्य तस्याः अनुमत्या किं करोति, लङ्कां प्रविशति। ततः जानक्याः, सीतादेव्याः अन्वेषणं कुर्वन् आसीत्, तथापि सीता माता न लभ्यते। एवं यदा अन्वेषणं कुर्वन् आसीत्, तदानीं कस्मिंश्चित् भवने सः सुप्तं रावणम् अपश्यत्
इति अस्य श्लोकस्य सारः। प्रकाश मोहिनी भगिनी व्याकरणांशान् वदतु। लंका अधिदेवताम् आकारात् स्त्रीलिंग द्वितीया एकवचन। जित्वा जी धातु त्वा प्रत्यय। त्वा प्रत्यय सम्यक्। ताम दकारांता स्त्रीलिंग द्वितीया एकवचन। प्रा उपसर्ग विष धातु लबंता। सम्यक्। अनिल आत्मजा अकारांत पुल्लिंग। नो, इट विल बी आत्मन। अनिल आत्मन नकारांत। आत्मजः अकारांत तो प्रथमा एकवचन। सम्यक्। आकारांत सीताम् सीताम आकारांत स्त्रीलिंग द्वितीया एकवचन। सम्यक्। धन्यवादः भगिनी। अमिता भार्गव भगिनी। दिविजा भगिनी विचिन्वन्। विचिन्वन् वि उपसर्ग चिन् इति धातु क्षत्रि प्रत्यय प्रथमा विभक्ति एकवचन। सम्यक्। अद्राक्षीत् अत्र दर्श इति धातु लकार लुंग लकार वा प्रथम पुरुष एकवचन। निद्राणम नि उपसर्ग द्रा धातु क्षत्रि प्रत्यय। अत्र शानच् भवति। शानच् प्रत्यय द्वितीया एकवचन निद्राणम। निशि अत्र निश् इति प्रातिपदिकम् अस्ति। शकारान्तः शकारान्तः सम्यक्। शकारान्त सप्तमी एकवचन। सम्यक्। स्त्रीलिंग। रावणम अकारान्त पुल्लिंग द्वितीया एकवचन। अस्तु सम्यक्। धन्यवादः भगिनी। धन्यवादाः। अत्र प्रायः निशि इत्यत्र प्रायः नूतनतया स्यात्। निश् इति तत्र प्रातिपदिकं भवति। सप्तमी विभक्तौ एकवचनरूपं निशि इति। निशा इति भिन्नं। निशा इति आकारान्त स्त्रीलिङ्गः। अत्र तु निश् इति। निश् इत्यत्र रात्रिः इत्यपि अर्थः अस्ति। राम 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 भगिनी। पाठयामि, अनुवदतु। अपश्यंस्तत्र वैदेहीम् अपश्यस्तत्र वैदेहीम् अपश्यस्तत्र वैदेहीम् अपश्यंस्तत्र वैदेहीम् अपश्यं तत्र वैदेहीम् अपश्यंस्तत्र वैदेहीम् तत्र विचिन्वानस्ततस्ततः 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 अशोकवनिकां गत्वा सीतां खिन्नां ददर्श सः सीतां खिन्नां ददर्श सः सीतां खिन्नां ददर्श सः। धन्यवादः। प्रेमा भगिनी पदविभागं करोतु। नमस्ते भगिनी। अपश्यन् तत्र वैदेहीं विचिन्वानः ततस्ततः और ततः ततः अशोकवनिकां गत्वा सीतां खिन्नां ददर्श सः। सम्यक्। धन्यवादः भगिनी। अपश्यन् तत्र वैदेहीं विचिन्वानः ततः
अशोकवनिकां गत्वा सीतां खिन्नां ददर्श सः इति पदविभागः। तत्र अन्वयः कथम् इति चेत् सः मारुतिः तत्र कुत्र इति पश्यामः। वैदेहीम् अपश्यन् ततः विचिन्वानः अशोकवनिकां गत्वा खिन्नां सीतां ददर्श इति अन्वयः। तत्र इत्युक्ते हियर् एण्ड् देर् सः इतस्ततः तत्र अत्रापि पश्यति तत्र पश्यति सीता न दृश्यते इति एवं तत्र देर् सीताम् अपश्यन् न पश्यन् अपश्यन् इति भवति। सीताम् अदृष्ट्वा अथवा सीतायाः दर्शनम् अप्राप्य सः किं करोति इतस्ततः विचिन्वानः इतस्ततः एव सर्चिङ्ग् हियर् एण्ड् देर् सर्वत्र विचिन्वानः अशोकवनिकां गत्वा अशोकवनिकां गच्छति। अशोकवनम् इति किञ्चित् वनम् आसीत् तत्र तं वनं सः प्रविशति। तत्र गत्वा किं पश्यति सीतां पश्यति। कीदृशी आसीत् सीता खिन्नां सीतां सीता खिन्ना आसीत् म्लानमुखी आसीत् तादृशीं सीतां सः अपश्यत् ददर्श इति अस्य श्लोकस्य सारः। अत्र खिन्नां सीताम् इति विशेषं खिन्नाम् इति विशेषणम् अन्वयार्थं पश्यामः। सः हनुमान् तत्र वैदेहीम् अपश्यन् सीतां न पश्यन् अथवा आफ्टर् नाट् फैण्डिङ्ग् सीता इतस्ततः अन्विष्यमानः। कथम् इति चेत् आफ्टर् सर्चिङ्ग् हियर् एण्ड् देर् he did not find anywhere, he did not find Sita. So विचिन्वानः अशोकवनिकां गत्वा तदानीं then he sees one upavana which is known as Ashokavana. He sees that vana and he goes there. तत्र गत्वा after going to Ashokavana सः किं पश्यति सः सीतां खिन्नां दुःखितां जानकीं सः पश्यति अद्राक्षीत् इति अन्वयार्थः। सो भावार्थं पश्यामः। एवं यदा सः सर्वत्र एवं सीतायाः अन्वेषणसन्दर्भे एकस्मिन् भवने सः रावणं पश्यति। ततः सः रावणः अस्ति सीता अत्र नास्ति इति विचिन्त्य पुनः सः सर्वत्र अन्वेषणं करोति। परन्तु कुत्रापि सः सीतां यदा अन्वेषणं कुर्वन् आसीत् सीतां तत्र कुत्रापि सः न दृष्टवान्। अतः पुनः सः किं करोति सीता न दृश्यते इति तूष्णीं सः न उपविशति। परन्तु he again start searching for Sita. So इतस्ततः सर्वत्र अत्र मया पूर्वं दृष्टम् अत्र न उपलब्धा सीता पुनः अन्यत्र गच्छति तत्रापि न उपलब्धा। एवं इतस्ततः he went here and there and later he saw Ashokavana. Tatra he entered that Ashokavana. Tatra Shimshipa taroho upari upavishati. Tatra pashyati saha सीतां दृष्ट्वा तत्र उपविश्य किं करोति सीतां पश्यति। कीदृशीं सीतां सः पश्यति इति चेत् खिन्नां सीतां सः पश्यति म्लानमुखीं सीतां सः पश्यति। एवं हनुमान् अन्ते बहुत्र अन्वेषणं कृत्वा अन्ते अशोकवने सीतां सः पश्यति इति अस्य श्लोकस्य तात्पर्यं। व्याकरणविशेषान् केऽपि वदन्ति वा? अमिता भगिनी अमिता भगिनी अपश्यन् दृश्यप्रेक्षणे दृश् धातु अपश्यन् is it shatru or here it is samasa will be here na pashyan
अपश्यन् इति भवति। न पश्यन् अपश्यन् नै तत्पुरुषः हम्म, तत्र अव्यय हम्म, वैदेहीं वैदेही प्रातिपदिकम् and स्त्रीलिङ्गः ईकारान्तः स्त्रीलिङ्गः वैदेही प्रातिपद द्वितीय विभक्ति एकवचनं सम्यक्। चिन्तवान् विचिन्वानः विचिन्नवानः is it Chanach? Yes. Chanach. Vi upasarga plus chinta dhatu plus Chanach. ततः ततः चिञ्चयने ततः ततः अव्यय सम्यक्। अशोकवनिकाम् अशोकवनिका आकारान्त स्त्रीलिङ्गः अशोकवनिका प्रातिपदिकं द्वितीय विभक्ति एकवचनं। सम्यक्, धन्यवादः भगिनी। धन्यवादः। सो अत्र विचिन्वानः इत्यत्र वि इति उपसर्गः चीचयने चिनोति इति तत्र लट्लकाररूपं भवति। चयने इति धातुः अयमपि कृत् प्रत्ययः तत्र शानच् प्रत्ययः भवति। तदानीं विचिन्वानः इति रूपं प्राप्यते। अन्यत्र सम्यक् उक्तं। नलिनी भगिनी। गत्वा गम धातु त्वा प्रत्ययं गत्वा सीतां सीता आकारान्तक स्त्रीलिङ्गः द्वितीया विभक्ति एकवचनं खिन्नां खिन्ना आकारान्तः स्त्रीलिङ्गः खिन्ना शब्दः द्वितीया विभक्ति ददर्श ददर्श is what you normally said, no? What is that? Dadarsha lit lakarah, correct? Yes. Lakarah drish dhatu. drish dhatu lit lakara पुरुषवचन प्रथम पुरुषः एकवचनं। सम्यक्। सः सः तत् शब्दः प्रथमा विभक्ति एकवचनं। सम्यक्, धन्यवादः भगिनी। धन्यवादः। एवं तत्र किम् इदानीं सः सीतां पश्यति इति एतावत्पर्यन्तं तत्र रामोदन्ते सुन्दरकाण्डः इत्यत्र आञ्जनेयः समुद्रोल्लङ्घनं कृत्वा ततः मैनाक सिंहिका सुरसा इत्यादीन् विजित्य क्वचित् यत्र अपेक्षायां सत्यं तत्र तेषां हननं च कृत्वा सः लङ्कादिदेवतायाः अनुमत्य किं लङ्कां पुरीं प्रविश्य तत्र निद्राणं रावणं पश्यति। ततः बहुत्र अन्वेषणं कृत्वापि सः सीताम् अपश्यन् अन्ते अशोकवनं गच्छति। तत्र खिन्नां सीतां सः पश्यति। एवम् एतावत्पर्यन्तम् अद्य अस्माभिः ज्ञातम्। अग्रिम वर्गे ततः अग्रे किं भवति इति पश्यामः। प्रश्नाः सन्ति चेत् प्रष्टुम् अर्हन्ति। You can just lower all your hands. If you have questions, you can raise your hand. In the chat Q&A, no questions. So, Gopal Mahodaya. Ram. Ramodante, how do we split that word? Rama Udanta. Rama Udanta. Ramasya Udantah Ramodantah. Udanta, what is the meaning of Udanta? Udanta means Katha is also there. Paryayapada. Ramo Udantah. Thank you. धन्यवादाः। राधा कृष्णन् भगिनी वा महोदयः वा?
na apasyan na pashya, how it will come, madam? So तत्र किं भवति नै तत्पुरुषसमासः इति भवति यत्र इदानीं नेगेटिव् मध्ये न दृष्टवान् इति कथयितुं तत्र अपश्यन् इति तत्र नै तत्पुरुषः उपयुक्तः अस्ति महोदय. Okay, धन्यवादः गुरुजी. धन्यवादः. Any other questions? Yes, Mahalakshmi Bhagini. Okay, Bhuvaneshwari Bhagini, any questions? Sitaraman Mahodaya. नमो नमः. नमो नमः. पदं कथं भवति नीत्या? नीति इति शब्दः. नीतिः नीति नीतयः यथा मतिशब्दः भवति तथा. नीतिः इत्युक्ते तत्र न्यायः इत्यपि एवं समान अर्थं भवति अतः. धन्यवादः. So तत्र श्लोकानां कण्ठस्थीकरणेन what is the benefit इत्युक्ते if the questions comes directly from the shloka then it will be very easy to answer, and if you remember or practice by heart the shlokas, you will know the story how it goes. Then also you can write the whenever if they ask the summary of that particular shloka, then it is easy to write. So we are practicing this from the Kantapatha Abhyasa. We have started from the last 2 classes, I think. So if you practice, it will be better, Bhagini. So Mahalakshmi Bhagini. Apashyan can be past tense also, right? Instead of a passion, it can be na passion. No. It can be past tense also, right? So according to the dhatu you are saying, right, Bhagini? Yes. So there apashyat is the form. How agachat agachatam agachan, apashyat apashyatam apashyan, you are saying there apashyan iti. So but the apashyan, the form is in plural, bahuvachana form, but here it is singular, which refers to which is apashyan na drishtavan, which refers to Hanuman apashyan iti. So here the dhatu form is not, we should not take here. That is the one thing. Astu, dhanyavadah. Dhanyavadah. Prayah अन्ये प्रश्नाः न सन्ति. Then we'll close the session now and keep practicing. So I think you may have received some Google form to fill your details and all. Hope you have filled already. If you have not filled, please check your mails, and if you are in the WhatsApp group, please check there, and request you to fill end of the day so that later the further notification you will be receiving. Dhanyavadah. Ram Ram.